श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते कर्मकर्तृतिङ्प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र द्वितीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् द्वितीये पाठे विगतपाठे आरब्धं कर्मवत् कर्मणा तुल्यक्रियः इति सूत्रम् एव अस्माभिः मुख्यतया पठितं। तत्सूत्रविषये एव अस्माभिः विचारः क्रियमाणः वर्तते। तत्सम्बद्धानि वार्तिकानि च आरब्धानि वर्तन्ते गतपाठे। तत्र विगतपाठे या शङ्का उद्भाविता यत् भावे लकारे कर्तुः द्वितीया स्यात् अस्मात् अतिदेशात्, नाम कर्मवत् कर्मणा तुल्यक्रियः इति अतिदेशात् इति चेत् तन्न वक्तव्यं। कुतः लकारवाच्यः एव हि कर्ता कर्मवत्। तत्र लकारप्रश्लेषस्य गतसूत्रे लकारप्रश्लेषयुक्तिः अत्र गतसूत्रे लकारप्रश्लेषः अत्र अनुवृत्तः। तत्प्रश्लेषसामर्थ्यात् अयमर्थः अत्र स्वीक्रियते, लकारवाच्यः एव कर्ता कर्मवत् स्यात् इति। तत्रैव उक्तं यत् अत एव कृत्यक्तखलर्थाः कर्मकर्तरि न भवन्ति किन्तु भावे एव। अतः भेत्तव्यं कुशलेन इति भेत्तव्यमिति भावप्रयोगः एव भवति इति। ततः पुनः तत्र पक्षान्तरम् उद्भाव्य तस्य निरासः कृतः, समाधानं दत्तं। तत्र उक्तं ननु पचिभिद्योः कर्मस्था क्रिया विक्लित्तिर्द्विधा भवनञ्च सैवेदानीं कर्तृस्था न तु तत्तुल्या इत्येतत् सत्यं। कर्मत्वकर्तृत्वावस्था भेदोपाधिकं तत्सामानाधिकरणक्रियायाः भेदमाश्रित्य व्यवहारः भवति इत्युक्तम्। अतः तत्र कर्मस्थया क्रियया तुल्यक्रियत्वं न भवति। पच्यते ओदनः भिद्यते काष्ठम् इत्यादिषु, पच्यते ओदनेन भिद्यते काष्ठेन इत्यादिषु इति न शङ्कनीयम् इति तत्र समाहितं। ततः दलप्रयोजनं दृष्टं। कर्मणा इति किं, तस्य समाधानम् उक्तं। करणाधिकरणाभ्यां तुल्यक्रिये पूर्वोक्ते साध्वसिरित्यादौ मा भूत् इति। किमुक्तं तत्र यत्र कर्मणि क्रियाकृतः विशेषः नैव ततः पूर्वं प्रत्युदाहरणचर्चा चलति खलु। कर्मणा किं तत्र उक्तं करणाधिकरणाभ्यां तुल्यक्रिये पूर्वोक्ते साध्वसिरित्यादौ मा भूत् किञ्च कर्तृस्थक्रियेभ्यः मा भूत्। इत्युक्तं। गच्छति ग्रामः आरोहति हस्ती अधिगच्छति शास्त्रार्थः स्मरति श्रद्दधाति वा इत्यादिकं तत्र पठितं। तदनन्तरं तत्र उक्तं यत्र कर्मणि क्रियाकृतः विशेषः दृश्यते यथा पक्वेषु तण्डुलेषु यथा च छिन्नेषु काष्ठेषु तत्र कर्मस्था क्रिया नेतरत्र न हि पक्वापक्वतण्डुलेष्विव गतागतग्रामेषु वैलक्षण्यम् उपलभ्यते। करोत्युपादानार्थः उत्पत्तिश्च कर्मस्था तेन करिष्यते घट इत्यादि यत्नार्थत्वे तु नैतत् सिद्ध्यति ज्ञानेच्छादिवद् यत्नस्य कर्तृस्थत्वात् इत्युक्तम्। ततः भाष्यप्रयोगस्यापि सङ्गतिः अस्माभिः विस्तरेण दृष्टा। एतेन अनुव्यवस्यमाने अर्थे इति व्याख्यातं, नाम समर्थितं। कर्तृस्थत्वेन यगभावाच्छनि कृते ओल्लोपे च रूपसिद्धेः, नाम अनुव्यवस्यमाने इत्येतस्य रूपसिद्धिः इत्थं भवति इति भावः। ताच्छील्यादौ अयं चानश् न त्वात्मनेपदम् इत्युक्तं। ततः वार्तिकम् अस्माभिः पठितं
अस्य उदाहरणचर्चा तु क्रियमाणा एव अस्ति। वार्तिकञ्च सकर्मकाणां प्रतिषेधो वक्तव्यः अन्योन्यं स्पृशतः अजाग्रामन्नैति तत्र विचारः प्रचलति। इदं वार्तिकं तु पठितमस्य अर्थः च दृष्टः अस्माभिः यत् सकर्मकाः सन्ति ये धातवस्तावत् तेषाम् अपि च द्विकर्मकेषु यत्र एकं कर्मकर्तृत्वं प्राप्नोति अपरं कर्म तु तथैव तिष्ठति तत्रापि सकर्मकत्वं भवति। तत्र च सत्सु सर्वेष्वपि निमित्तेषु कर्मवत् कर्मणा तुल्यक्रियः इत्यनेन कर्मवद्भावः मा भूत् इत्युक्तम्। सम्यक्। ततः गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। सकर्मकाणां प्रतिषेध इति एककर्मकाणां छीदिभीदिप्रभृतीनां कर्मणः कर्तृत्वविवक्षया अकर्मकाणां कर्तुः कर्मवत्वम् उक्तम्। ये तु द्विकर्मकाः कर्मणः कर्तृत्वविवक्षायामपि सकर्मकाः धातवः तेषां धातूनां कर्मकर्तुः कर्मवत्वप्रतिषेधो वक्तव्यः इत्यर्थः। अन्योन्यं स्पृशत इति कर्मवत्वे तु यकि तङि च स्पृश्येते इति स्यादिति भावः। सकर्मकाणां प्रतिषेधः इति उदाहरणान्तरमाह अजाग्रामं नयति इति अजाग्रामं स्वयमेव प्राप्नोति इत्यर्थः। अत्र नयनं प्रति अजायाः कर्मणः कर्तृत्वविवक्षायामपि ग्राममादाय सकर्मकत्वान् न कर्मवत्वम् इति भावः इति तत्र अस्माभिः उक्तम् इति एतावत् पर्यन्तः व्याख्याभागः अस्माभिः पठितः गतपाठे। ततः अयं द्वितीयः पाठः कर्मकर्तृतिङ्प्रकरणस्य प्रवृत्तो भूत्। अधुना तावत् अस्मत्क्रमे तिङन्ते कर्मकर्तृतिङ्प्रकरणस्यास्य तृतीयः पाठः तत्र आरब्धो भवति। तत्र अग्रे व्याख्याता किं कथयति नाम सकर्मकाणां प्रतिषेधो वक्तव्यः इत्यत्रैव विचारः प्रचलति। तत्र एकमुदाहरणं दृष्टं खलु अन्योन्यं स्पृशतः। अत्र कथं सकर्मकत्वं भवति इति व्याख्यात्रा तत्र पूर्वं प्रतिपादितमेव। नाम देवदत्तनिष्ठां नाम यज्ञदत्तनिष्ठां स्पर्शनक्रियां प्रति देवदत्तस्य कर्मत्वं देवदत्तनिष्ठां स्पर्शनक्रियां प्रति यज्ञदत्तस्य कर्मत्वम् एवं कर्तृत्वम् अपि उभयोः ज्ञेयं कर्मत्वं तु भवत्येव। एवं खलु। अस्तु तत्र अजाग्रामं नयति इत्यत्र व्याख्याता कथयति किम् इति चेत् वस्तुतस्तु गते अगते च ग्रामे वैलक्षण्याभावादेव अत्र कर्मत्वस्य अप्राप्तिरिति नेदम् अस्य वार्तिकस्य उदाहरणं किम् अजाग्रामं नयति। अतएव भाष्ये अन्योन्यमाश्लिष्यतः अन्योन्यं स्पृशतः अन्योन्यं सङ्गृह्णीतः इत्येव उदाहृतमिति शब्देन्दुशेखरे प्रपञ्चितं शब्देन्दुशेखरे स्पष्टं। नाम शब्देन्दुशेखरे अस्मिन् विषये विमर्शः कृतः वर्तते इति भावः। सम्यक्। ततः अग्रे वार्तिकं वर्तते। गतवार्तिकगतविशेषः सम्पन्नः अधुना गतवार्तिकविशेषः सम्पन्नः अधुना तत्र इदं वार्तिकम् अग्रे उच्यमानं वर्तते। नाम निषेधस्य विधानम् इदं वर्तते। अस्तु पश्यामः पठामः ज्ञास्यते। व्याख्याता इङ्गितं करोति दुहिपच्योरिति। मूले पश्यामश्चेत् दुहिपच्योर्बहुलं सकर्मकयोरिति वाच्यम् इत्यस्ति।
कथयति दुहिपच्योः इति षष्ठ्यन्तं बहुलमिति प्रथमान्तं सकर्मकयोः इति दुहिपच्योः इत्यस्य विशेषणम् इति अव्ययं वाच्यमित्यपि अव्ययं सकर्मकयोः इत्यपि षष्ठ्यन्तम् व्याख्याता कथयति कर्मवत्वमिति शेषः एवं खलु गतवार्तिकेन निषेधः कृतः पुनः इदानीं सूत्रेण यदुक्तं तदेव कार्यमत्र कार्यमाणं वर्तते नाम गतवार्तिकेन तत्र गौः पयो दुग्धे इत्यत्रापि कर्मवद्भावनिषेधः प्राप्यमाणः आसीत् परन्तु सः कर्मवद्भावनिषेधस्य बाधः एतेन वार्तिकेन क्रियमाणं वर्तते नाम कर्मवद्भावः अत्र प्राप्यमाणः वर्तते इति भावः व्याख्याता कथयति अनयोर्द्विकर्मकत्वात् कयोः दुह इति धातोः पच् इति धातोः च दुह्याच् पचदण्ड् इत्यादिषु अन्तर्भवति खलु अनयोः द्विकर्मकत्वात् एकस्य कर्मणः कर्तृत्वविवक्षायामपि अन्यकर्मणा सकर्मकत्वात् अत्र शूर्व इति जातमस्ति पूर्व इति कुर्वन्तु तत्र दोषः जातः अस्ति टङ्कणे पूर्व इति पूर्ववार्तिकेन कर्मवत्वनिषेधे प्राप्ते प्रतिप्रसवोऽयं कर्मवत्वनिषेधे प्राप्ते सति अयं प्रतिप्रसवः निषेधस्य निषेधः प्रतिप्रसव इत्युच्यते पूर्वं पठितं वर्तते अस्माभिः विशेषेण पुनः श्रूयमाणं वर्तते एवं खलु तर्हि एतेन पुनः कर्मवद्भावः प्राप्यते कयोः द्विपच्योः कीदृशयोः सकर्मकयोः कथञ्च बहुलन् इति अस्ति बहुलम् इत्येतस्य प्रयोजनं तु अनुपदमेव अग्रे स्फुटीभविष्यति सम्यक् ततः अग्रे इदानीम् एतद् वार्तिकोदाहरणसम्बद्धं सूत्रम् अस्ति उच्यमानं तत् सूत्रं वयं पठामः सूत्रं व्याख्याता इङ्गितं करोति नदुः मूलं पश्यामश्चेत् नदुः स्नुनमां यक्तिणौ इति एवं खलु दुह स्नु नम् येषां द्वन्द्वः एवं खलु न इति अव्ययपदं भवति दुह स्नु नमां नुम् इति न नम् अत्र इतरेतरयोगद्वन्द्वः भवति दुहश्च स्नुश्च नं च दुहस्नुनमः तेषां दुहस्नुनमः दुहस्नुनमां सम्यक् यक्चिणौ यक् च चिण च यक्चिणौ इतरेतरयोगद्वन्द्वः कर्मकर्तरि इति मूलसूत्रार्थः द्रष्टव्यः येषां कर्मकर्तरि यक्चिणौ न स्तः एवं खलु कर्मकर्तुः दुहिपच्योर्बहुलं सकर्मकयोरिति वाच्यमित्यनेन कर्मवद्भावः क्रियते कर्मवद्भावकारणात् यगादयः प्राप्ताः भवन्ति तेषु अपि यक्षिणोः निषेधः प्रकृते क्रियते अन्ये तु भवन्ति सम्यक् व्याख्याता कथयति कर्मकर्तरि इति एतत्तु नानुवृत्तिलभ्यं नाम कर्मकर्तरि इति कर्मवत् कर्मणा तुल्यक्रियः इत्यत्र कर्मकर्तरि इति नोक्तं खलु कथयति पूर्वसूत्रानुपलम्भात् पूर्वसूत्रानुपलम्भात् नाम तत्र कर्मकर्तरि इति अर्थः तु नायाति खलु किन्तु कर्मवत् कर्मणा तुल्यक्रियः इति समभिव्याहारलभ्यमेव यतः प्राक्तनं सूत्रं कर्मवत् कर्मणा तुल्यक्रियः इत्येव खलु वर्तते सप्ताशीतितमं सूत्रं तद् वर्तते एतत्तु
सत्यं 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 नवाशीतितमं सूत्रं वर्तते। यतः इतः पूर्वं तु तपस्तपः कर्म कस्यैव इति पठिष्यमाणं सूत्रं मध्ये वर्तते। अतएव कथयति व्याख्याता किम् एतत्तु नानुवृत्तिलभ्यं पूर्वसूत्रानुपलम्भात् नाम पूर्वं मध्ये सूत्रं वर्तते इति भावः, किन्तु कर्म तु कर्मणा तुल्यक्रिया इति समभिव्याहारलभ्यमेव। कर्मवत् कर्मणा तुल्यक्रियः इत्यत्र यः विषयः उक्तः तद्विषयस्य समभिव्याहारः प्रकृते वर्तते। तद् सूत्रप्रसङ्गः प्रकृते अनुवर्तते इति भावः इति चेत् तत्र यः विषयः सम्बध्यते सः विषयः अत्रापि सम्बद्धो भवति इति भावः। कर्मकर्तुः विषयः सम्बध्यते इति भावः। कर्मवत् कर्मणा तुल्यक्रियः इत्यत्र उच्यते। उपायान्तरमपि अत्र उच्यमानं वर्तते। किम् अचः कर्मकर्तरिति मण्डूकप्लुत्या तनुवृत्तिर्वा एवं खलु। बहु पूर्वं वर्तते सूत्रम् अस्मिन्नेव पादे द्विषष्टितमं सूत्रम् अथवा द्वाषष्टितमं सूत्रं वर्तते। इदं तु नवाशीतितमं सूत्रं वर्तते। अतः मण्डूकप्लुतिन्यायः च अनुवृत्तिविषये अस्माभिः पूर्वं श्रुत एव वर्तते इति भावः। अग्रे उच्यते तर्हि सूत्रार्थः ज्ञातः। अग्रे कथयति दुहेरनेनिति कथयति दुहेः अनेन यकः एव निषेधः। कथयति न दुहस्नुनमाम् इत्यनेन दुहेः कर्मकर्तरि यकः एव निषेधः भवति इति भावः। एवं खलु। ततः कथयति चिणतु दुहश्च इति वक्ष्यमाणसूत्रेण विकल्पितः वक्ष्यते इत्यर्थः। नाम चिणः निषेधः न, तस्य तु विकल्पः अग्रे वक्ष्यते इति तत्र अर्थः उक्तः। सम्यक्। अग्रे कथयति कर्मकर्तरि तशब्दे परे दुहश्चिण्वा इति तदर्थः। दुहश्च अचिरेण सूत्रं पठिष्यते। अग्रिमं सूत्रं ततः अग्रिमं च सूत्रं। कथयति चिणतु विकल्पेन इष्यते इति क्वचित् पाठः। मूले चिणतु विकल्पिष्यते इति अस्ति खलु। क्वचित् विकल्पेन इष्यते इत्यपि पाठः दृश्यते इति भावः। कथयति दुग्धे इत्यत्र प्रक्रियां दर्शयति। शप् लुगिति मूले पश्यामः। तत्र दुहेः कर्मकर्तरि यकि निषिद्धे शप् प्रवर्तते इति। दुहेः कर्मकर्तरि यकि निषिद्धे शप् प्रवर्तते इति भावः। तस्य अधिप्रवृत्तिभ्यः शपः इति लुगित्यर्थः पूर्वं पठितम् अस्ति अदादौ सम्यक्तया विस्तरेण। सम्यक् उदाह्रियते। किम् गौः पयो दुग्धे इति, अन्यथा दुह्यते इति किमपि भवति स्म। तर्हि गौः स्वयमेव पयः उत्सृजति इत्यर्थः। कर्मकर्तृभूतायां गवि लट् गौः अत्र कर्मकर्तृभूता वर्तते। सम्यक् कर्मकर्त्री वर्तते इति भावः। अग्रे कथयति स्वरिते त्वेपि भावकर्मणोः इत्यात्मनेपदमेव। नाम प्रकृते स्वरितं यतः कर्तृविवराय क्रियाफले इत्यनेन परगामिनि क्रियाफले कदाचित् परस्मैपदमिति न शङ्कनीयं। कुतः अत्र भावकर्मणोः इत्यनेन आत्मनेपदमेव भवति इति भावः। एवं खलु। कथयति न दुःस्नुनुमां यक्चिणोः इति न यक्, तत्तु उक्तमेव। गां पयो दुग्धे इति तु नोदाहृतं। गां पयः दुग्धे कुतः नोदाहृतं। कथयति गौणे कर्मणि दुह्यादेः लादयो मताः।
गौणे कर्मणि एव दुह्यादेः लकारः भवति इति भावः। दुह्यादीनां धातूनां लकारः भवति इति भावः। अतः कर्म तु अत्र गौः एव वर्तते, अतः तस्य अभिहितत्वात् प्रथमा भवति, अतः गां पयोदुग्धे इति न सम्भवति इति भावः। तच्च श्लोकार्धवार्तिकेन पूर्वमस्माभिः विस्तरेण पठितमेव भावकर्मतिङ्प्रकरणस्य अन्ते। एवं खलु इति दुह धातोः विषये विशेषः कश्चन उक्तः, कश्चन विशेषः इतोपि वक्तव्यः वर्तते। दुहश्च इति अग्रे वक्ष्यते, तत्र कर्मकर्तरि इत्येतस्य अनुवर्तनमपेक्ष्यते। अतः तत्सूत्रम् आदौ अत्र उच्यमानं वर्तते। यद्यपि दुहधातुना अचः कर्मकर्तरि इत्येतस्य सूत्रस्य साक्षात् सम्बन्धः नास्ति, सम्यक्, यतः दुह इति धातुः अजन्तः नास्ति, तथापि अत्र अनुवृत्तिसौकर्यार्थम् इदं सूत्रं पठ्यमानं वर्तते इति व्याख्यात्र वक्ष्यते, मूले एव वक्ष्यते। तत्र सूत्रं पठामः। अचः कर्मकर्तरि इत्यस्ति। अचः इति तत्र पञ्चम्यन्तं भवति, एकवचनं, पञ्चम्याम् एकवचने भवति। कर्मकर्तरि इति च सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। सम्यक्। कर्म च असौ कर्ता च कर्मकर्ता तस्मिन् कर्मकर्तरि, एवं विग्रहः अत्र ज्ञेयः। अग्रे व्याख्याता कथयति। च्लेः सिच् इत्यतः च्लेरिति, चिण्ते पदः इत्यतः चिण्ते इति। दीपजनबुधपूरितायिप्यायिभ्यः इत्यादि सूत्रमस्ति खलु। दीपजनबुधपूरितायिप्यायिभ्योऽन्यतरस्य कथयति इत्यतः अन्यतरस्याम् इत्यनुवर्तते। धातोरेकाचोहलादेः क्रियासमविहारे यङ् इत्यतः अनुवृत्तस्य धातुग्रहणस्य अचाविशेषितत्वात् तदन्तविधितात् तदाह अजन्तादित्यादिना। एवं खलु। तत्र सूत्रार्थः द्रष्टव्यः। कथयति मूले। अजन्तात् च्लेः चिण्वा स्यात् कर्मकर्तरि तशब्दे परे इति। लकारः कर्मकर्तरि भवेत्, तस्य स्थाने तशब्दः जातः स्यात्, एवं खलु। तादृशे तशब्दे परे अजन्तात् अजन्तः कः? धातुः कश्चन इति भावः। इति सूत्रार्थः दृष्टः। उदाह्रियते। किमुदाह्रियते पश्यामः। अकारी इति मूले अस्ति खलु। अकारी इति कथयति। लुङि अस्ति अयं विशेषः। नाम यत्र विशेषः तत्र तमेव क्रियापदं दर्शयन् अस्ति। क्रियापदस्य निर्माणक्रमः तु सर्वोपि पूर्वं पठितः एव अस्ति अस्माभिः। अस्तु। ततः कथयति अकारिति कटः स्वयमेव शेषः कर्मकर्तरि लुङ्। नाम अकारीति तत्र शेषः योजनीयः वाक्यस्य अवगमनाय। कः शेषः इति चेत् कटः स्वयमेव, नाम अकारि कटः स्वयमेव। कथयति च्लेश्चिण् वृद्धिः रपरत्वम्, एवं खलु। चिणो लुक् इति तशब्दस्य लुक् इत्युक्तम्। अकारि इति सिद्ध्यति। अग्रे कथयति अकृतयेति। मूले उदाहरणं दृश्यते खलु। अकृता व्याख्याता कथयति चिणभावपक्षे, नाम चिण् यस्मिन् पक्षे न भवति, केन? अचः कर्मकर्तरि इत्यनेन। ह्रस्वादङ्गात् इति सिचो लोपः, अतः अकृता इति रूपं दृश्यते। सम्यक्। इदानीं मध्ये किञ्चित् उक्त्वा पुनः
दुहधातुविषये एव अवशिष्टान् विशेषान् प्रति आगच्छति। तदर्थमग्रिमं सूत्रमुच्यते। दुहश्च साक्षात् अव्यवहितम् अग्रिमं सूत्रं वर्तते। दुहश्च इति दुहः इति तत्र पञ्चम्यन्तं पदं भवति। च इति तु अव्ययपदं भवति। समीचीनं। तत्र व्याख्याता कथयति अचः इति वर्जं पूर्वसूत्रं तत्र अनुवृत्तं यत् तत्सर्वम् इहानुवर्तते, तत्सर्वम् अत्रापि अनुवर्तते इति भावः। सम्यक् कथयति कर्मकर्तरि तशब्दे परे दुहेश्चिण् वा स्यादित्यर्थः स्पष्टः इति न व्याख्यातम्। मम सूत्रार्थः स्पष्टः एव वर्तते, अतः तस्य अत्र व्याख्यानं न कृतं मूले इति भावः। कथयति अनुवृत्तिसौकर्यार्थमेव पूर्वसूत्रं प्रकृतदुहधातौ अनुपयुक्तम् अप्युपन्यस्तं, नाम अनुपयुक्तम् अपि उपन्यस्तम् अनुवृत्तिसौकर्यार्थं। यतः ततः कर्मकर्तरि इत्येतस्य अनुवर्तनमपेक्षितं खलु, अतः एवं खलु। उदाहरणम् अदोहि कथयति दुहेः कर्मकर्तरि लुङ्, एवं खलु। यत्र विशेषः स एव विशेषः उच्यमानः अस्ति, अन्यत्र तु सर्वोऽपि प्रक्रियागतविशेषः अस्माभिः पूर्वम् एतावता तिङन्तभागे पठितः वर्तते। अस्तु, कथयति दुहेः कर्मकर्तरि लुङ् स्वयमेव गौः पयः इति शेषः, नाम अदोहि स्वयमेव गौः इति वाक्यपूर्तिः कर्तव्या। तेनैव प्रकृते अर्थावबोधोऽपि भवति। कथयति चिण्पक्षे लघुपदगुणः अदोहि इत्यत्र लघुपदगुणः भवति। दो दो इत्यत्र दकारोत्तरवर्तीयः उकारः, तस्य गुणः भवति इति भावः। एवं खलु। गुणद्वारा ओकारश्रवणं भवति इति भावः। अग्रे कथयति चिणभावपक्षे दुहश्च इत्यनेन चिणभावपक्षोऽपि वर्तते, चिणः अभावपक्षोऽपि वर्तते खलु। तत्र कथयति पक्षे क्स इति मूले उक्तं खलु, पक्षे क्सः। कथयति शल इगुपदहादिनिटः क्सः इत्यनेन इति शेषः इत्यनेन इति भावः। अग्रे कथयति लुग्वा सूत्रं पठितं खलु पूर्वं। किं तद्? आम्, लुग्वा दुहदिह लिह गुहामात्मनेपदे दन्त्ये इति समग्रं सूत्रं। व्याख्याता किञ्चित् कथयन् लुग्वा दुहदिह लिह गुहां, समग्रं सूत्रं लुग्वा दुहदिह लिह गुहामात्मनेपदे दन्त्ये। कथयति इति क्सस्य पाक्षिको लुगित्यर्थः। क्स इत्येतस्य पाक्षिकः लुगत्र भवति इति भावः। सम्यक्। अग्रे कथयति आम्, तर्हि पाक्षिकः लुग् भवति, तर्हि लुकः पक्षे अदुग्धः इति रूपं भवति, लुगभावपक्षे अधुक्षत इति रूपं भवति इति भावः। तर्हि प्रथमपुरुषस्य एकवचने अदोहि अदुग्ध अधुक्षत इत्यादीनि रूपाणि अत्र सिद्धानि इति त्रीणि रूपाणि अत्र सिद्धानि लुङि। सम्यक्। इति दुहधातुसन्दर्भे तत्रापि कर्मकर्तुः प्रसङ्गे विशेषः एतावान् दृष्टः। सम्बन्धः वार्तिकेन अस्ति। क्व दुहिपत्योर्बहुलं सकर्मकयोरिति वाच्यं कर्मवद्भावः खलु, तत्र प्रतिप्रसवः खलु, निषेधस्य निषेधः प्रतिप्रसवः। तत्र एतावता दुहधातोः विषये उक्तम् अभूत्। अधुना तावत् अग्रे पचधातोः विषये वक्ष्यते। तदेव च व्याख्याता कथयन् अस्ति। अथ दुहिपत्योरित्यत्र, नाम दुहिपत्योर्बहुलं सकर्मकयोरिति वाच्यम् इत्यत्र
उदुम्बरः फलं पच्यते इति नाम तत्र कथयति इत्यत्र पचेरुदाहरति पूर्वम् उदाहरणकथनात् पूर्वं किं कथयति पचेरुदाहरति नाम दुहिपच्योर् इत्यत्र पचेरुदाहरति किम् उदाहरणम् उदुम्बरः फलं पच्यते इत्यस्ति व्याख्याता कथयति उदुम्बरवृक्षं फलं पचति कालविशेषः इत्यत्र द्विकर्मकः पचिः उदुम्बरवृक्षं फलं पचति कालविशेषः कालविशेषः इति कुतः उच्यते उदुम्बरवृक्षं फलं पचति कालविशेषः नाम कालेन तत्र पाकः जायते अपक्वावस्थातः पक्वावस्था प्राप्यते इति द्विकर्मकः पचिः नाम पचि धातुः अत्र द्विकर्मकः भवति द्विकर्मकः अत्र अस्ति इति भावः कथयति इह तु उदुम्बरः वृक्षः स्वयमेव कालविशेषम् अनपेक्ष्य फलं पक्वाश्रयं करोति इत्यर्थः कालः नापेक्षितः स्वयमेव झटिति झटिति एव अत्र सौकर्येण एव फलानि पक्वानि जायमानानि वर्तन्ते इति भावः कथयति अत्र उदुम्बरस्य गौणकर्मणः कर्तृत्वेन विवक्षायां फलेन प्रधानकर्मणा सकर्मकत्वात् सकर्मकाणां प्रतिषेधः इति कर्मवत्वस्य प्रतिषेधे प्राप्ते दुहिपत्योः अर्थात् दुहिपत्योर्बहुलं सकर्मकयोरिति वाच्यम् इति कर्मवत्वस्य प्रतिप्रसवाद् यगादिकमिति भावः अतः पच्यते इति श्रूयते इति भावः अत्र भाष्यस्थः कश्चन विचारः उच्यमानः वर्तते मूले यद्यपि नोक्तः व्याख्यात्र उच्यमानः वर्तते यथामति पठित्वा अवगन्तुं यत्नं कुर्मः कथयति अग्रे वस्तुतस्तु भाष्ये द्विकर्मकेषु पचेः अपरिगणनात् न द्विकर्मकत्वमिति कारकाधिकारे प्रपञ्चितमस्माभिः पचेः द्विकर्मकत्वं न भवति इति प्रपञ्चितमिति कथयति तथा च कर्मकर्तरि फलं पच्यते इत्यत्र उदुम्बरः फलं पच्यते इत्यत्र इति भावः फलस्यैव कर्मतया तस्य कर्तृत्वविवक्षायां पचेः अकर्मकत्वात् नाम पचेः अकर्मकत्वं खलु जायते तर्हि सकर्मकाणां प्रतिषेधो वक्तव्यः इति वार्तिकमिति पूर्वं पठितं खलु इति प्रतिषेधस्य अप्रसक्तेः प्रतिप्रसवविधिरयं व्यर्थः इति यद्यपि एतदनन्तरं यद्यपि अत्र कौमा अपेक्षितः नाम अर्धविरामः अपेक्षितः तथापि अत्र मते नाम द्विकर्मकत्वमते इति भावः इति चिन्तयामि अहम् उदुम्बरः फलं पचति इत्यत्र कर्तृलकारे पचेः कर्तृस्थक्रियत्वात् कर्मस्थक्रियात्वाभावात् उदुम्बरः फलं पच्यते इति कर्मकर्तरि कर्मतो कर्मणा तुल्यक्रियः इति कर्मवत्वस्य अप्राप्तौ दुहिपच्योः इति कर्मवत्वस्य बहुलं पचेः अपूर्वविधिरिति अन्यत्र विस्तरोः तथा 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 पच्चधातोः विषये दुहिपच्योर्बहुलम् इत्यादिवार्तिकं प्रतिप्रसवभूतं न अपूर्वः एव विधिः इत्युच्यते इति अन्यत्र विस्तरः प्रयोगस्तु अस्ति अयम् उदुम्बरः फलं पच्यते अपूर्वविधिना वार्तिके साध्यते इति वार्तिकेन साध्यते इति भावः दुहधातोः सन्दर्भे तु प्रतिप्रसवे एव पचधातोः विषये तु अपूर्वविधिः इति अन्यत्र विस्तरः नाम अन्यत्र क्वचित् शेखरादिषु वा अथवा अन्यत्र क्वचित् ग्रन्थे इदं प्रतिपादितं स्यात् तत्र द्रष्टव्यं समीचीनम् अग्रे पश्यामः कः विशेषः अस्ति इति कथयति सृजियुज्योः श्यंस्तु इति वार्तिकम् इदानीं बहुलग्रहणसामर्थ्यात् अत्र केचन विशेषाः प्रयोगं लक्ष्यीकृत्य उद्भूताः ते विशेषाः वार्तिकमाध्यमेन उच्यमानाः सन्ति एवं खलु
तत्र वार्तिकमस्ति सृजियुज्योः श्यंस्तु सृजिज्योः इति षष्ठ्यन्तं श्यन् इति प्रथमान्तं तु इति तु अव्ययपदं भवति अवधारणादौ। सम्यक् कथयति सृज्योः श्यंस्तु इति वार्तिकम् अनयोः सकर्मकयोः इति तद्भाष्यम्। तत्र मूले उक्तं खलु अनयोः सकर्मकयोः। अनयोः नाम सृजि युज्योः, सृज् धातुः युज् धातुश्च। अनयोः सकर्मकयोः कर्ता यः वर्तते बहुलं कर्मवत् यगपवादश्च श्यन्वाच्यः इत्यर्थः। नाम बहुलग्रहणद्वारा प्रकृते कर्मवद् यगपवादश्च नाम कर्मवद्भावात् तत्र यगादयः ये प्राप्ताः भवन्ति तेषामपि अपवादभूतः श्यन् इति प्रत्ययः अत्र विकरणत्वेन वाच्यः इति भाष्ये उच्यते। अनयोः सकर्मकयोः इत्यादि तद्भाष्यमिति व्याख्यात्र नाम मूले यः अर्थः उक्तः सः तद्भाष्यपरः इति भावः। कथयति अग्रे काश्चन अपेक्षिताः स्पष्टताः कुर्वन्नस्ति व्याख्याता, ताः अपि पठामः। कथयति अत्र सृजियुज्योः दैवादिकयोर्नग्रहणम् एवं खलु। दैवादिकयोः अत्र ग्रहणं नास्ति। कथयति कुतः तयोः अकर्मकतायाः उक्तत्वात्। तयोः अकर्मकत्वम् अस्माभिः उक्तं वर्तते पूर्वं। किन्तु सृजविसर्गे इति तौदादिकस्य युज्रियोगे इति रौधादिकस्य च ग्रहणं तत्र विसर्गः उत्पादनं यथा प्रजाः सृजतीति योगः संयोजनं यथा अश्वं युनक्तीति। रथादिना संयोजयतीति गम्यते। नाम सकर्मकत्वयोः एव अत्र ग्रहणं वर्तते गणान्तरयोः न तु दैवादिकयोः इति भावः। सम्यक्। इदानीं प्रकृते सृजधातोः विषये इतोपि विशेषः उच्यमानः वर्तते। तदर्थमग्रे वार्तिकं पठ्यते पुनः। किम् अस्ति वार्तिकं सृजेः श्रद्धोपपन्ने इति व्याख्याता इङ्गितं करोति। सृजेः श्रद्धोपपन्ने इति मूले पश्यामश्चेत् सृजेः श्रद्धोपपन्ने कर्तर्येवेति वाच्यम् इत्यस्ति। व्याख्याता कथयति श्रद्धायुक्ते मुख्यकर्तरि एव उक्तः विधिः इत्यर्थः। उक्तः विधिः कः? सृजियुज्योः श्यंस्तु नाम श्यन् इति यः विधिः उच्यमानः वर्तते सोऽयं विधिः श्रद्धायुक्ते मुख्यकर्तरि एव नाम श्रद्धायुक्तः मुख्यकर्ता भवेत्। तादृशे कर्तरि सति एव सृजधातोः कर्मवद्भावयगादीनाम् अपवादभूतः श्यन् भवति इति अर्थनिर्णायकविशेषम् इदं वार्तिकम् अस्माभिः पठ्यते। कथयति तत्र मुख्यकर्तरि अत्यन्ताप्राप्तं कर्मवत्वमिह बहुलं विधीयते। युजेस्तु कर्मकर्तर्येव उक्तविधिः इति भाष्यात् तत्रापि कर्मणि क्रियाकृतवैलक्षण्यस्य अभावात् अप्राप्तं कर्मत्वम् इह बहुलं विधीयते। कर्मवत्वे सति यकि प्राप्ते तदपवादः श्यन् विधीयते। तेन ञित्यादिर्नित्यम् इति उदात्तत्वं सिद्ध्यति। यकि तु तास्यनुदात्तेत् इत्यादिना लसार्वधातुकानुदात्तत्वे प्रत्ययस्वरेण यकः उदात्तत्वं स्यात् इति अन्येपि केचन विशेषाः एतद्वार्तिकसम्बद्धाः अत्र उक्ताः। समीचीनं। ततः सृज्यते सृजं भक्त इति उदाह्रियते। अत्र मुख्यकर्तरि लकारः, मुख्यकर्ता
भक्तः स च श्रद्धायुक्तः वर्तते। नाम राजादिने स्रजं निर्मान् अस्ति, अतः कथयति कर्मवत्वात् आत्मनेपदं, कर्मवद्भावः कृतः खलु, कर्मवद्भावः तु भवत्येव खलु, आत्मनेपदं भवति। यगपवादः स्यन् क्व सृज्यते इत्यत्र इति भावः। कोऽर्थः? तत्र श्रद्धया निष्पादयति इत्यर्थः इत्युक्तं खलु मूले। व्याख्याता अपि कथयति श्रद्धया निष्पादयति इत्यर्थ इति कथयति। धातूनाम् अनेकार्थत्वादिति भावः, नाम धातूनाम् अनेकार्थत्वात् एतादृशः अत्र श्रद्धोपपन्नार्थोऽपि गम्यते इति भावः। अग्रे कथयति सृज्यते स्रजं भक्तः इत्यत्र यदा तु निष्पादयति इत्येव अर्थः, न तु श्रद्धया इति, तदा सृजति स्रजम् इत्येव भवति। सम्यक्। अतः सृज्यते स्रजं भक्तः इत्यत्र सृज्यते इत्यत्र यकाराकारसङ्घातरूपः यः य इति शब्दः श्रूयमाणः वर्तते सः शनो लब्धः वर्तते इति भावः। सम्यक्। अग्रे कथयति अथ युजेरुदाहरति, युजधातुरपि अस्ति खलु, तस्य उदाहरणं युज्यते ब्रह्मचारीयोगम् इत्यस्ति खलु। अग्रे कथयति अत्र कर्मकर्तरि यगपवादः स्यन्निति भाष्यम्। सम्यक्। युज्यते इत्यत्र अग्रे कथयति योगश्चित्तवृत्तिनिरोधो योगशास्त्रप्रसिद्धः, ब्रह्मचर्यं स्त्रीसङ्गराहित्यं तद्योगाङ्गम् इति च योगशास्त्रप्रसिद्धम्। एवं खलु। सः नाम ब्रह्मचर्यं योगाङ्गं भवति, अष्टाङ्गयोगे भवति खलु। तत्र अहिंसा सत्यास्ते ब्रह्मचर्यापरिग्रहाः यमाः इति खलु उच्यते। अतः तेषु अष्टाङ्गयोगे प्रथमम् अङ्गं यद् यमः तत्रापि अवान्तरम् अङ्गं ब्रह्मचर्यम् इति भावः। कथयति योगः ब्रह्मचारिणं युनक्ति आत्मदर्शनेन संयोजयति इति कर्तृलकारे संयोजनक्रियायां योगः मुख्यकर्ता, ब्रह्मचारी तु कर्मेति स्थितिः। तत्र कर्मणो ब्रह्मचारिणः कर्तृत्वविवक्षायां युज्यते ब्रह्मचारी योगम् इति कर्मकर्तरि ब्रह्मचारिणि लकारः। कर्मत्वादेव यगपवादस्यन्। सम्यक्। ब्रह्मचारी प्राणायामाभ्यासादिश्रमबाहुल्यं विना स्वयमेव योगेन सम्बध्यते इति अर्थः अत्र ज्ञेयः इति भावः। अग्रे कथयति तत्र ब्रह्मचारिणि कर्मकर्तरि धात्वर्थसम्बन्धः अनुयोगितया वर्तते। इदानीं भाष्यस्थः विचारः कश्चन अत्र उच्यमानः वर्तते। युज्यते ब्रह्मचारीयोगमित्यत्र योगम् इत्यत्र द्वितीया कथम् इत्यत्र कश्चन विचारः क्रियमाणः वर्तते। कथयति तत्र ब्रह्मचारिणी कर्मकर्तरि धात्वर्थसम्बन्धः अनुयोगितया वर्तते, योगे तु प्रतियोगितया वर्तते इति स्थितिः। अनुयोगी प्रतियोगी इति ज्ञायते खलु सामान्यतया, तर्कसङ्ग्रहज्ञानमस्ति चेत् ज्ञायते। कथयति अग्रे तत्र यद्यपि प्रतियोगिनो योगात् सहयुक्ते प्रधाने इति तृतीयया भवितव्यं, नाम युज्यते ब्रह्मचारिणी योगेन इति तृतीयया भवितव्यं। कथयति तथापि युजेः प्रतियोगित्वावच्छिन्नसम्बन्धोऽर्थः। तत्र प्रतियोगित्वं फलं, सम्बन्धो व्यापारः, प्रतियोगित्वरूपफलाश्रयत्वाद् द्वितीया इति समाहितं शब्देन्दुशेखरे। मम शब्देन्दुशेखरे अत्र द्वितीया कथमिति विशिष्टेन सिद्धान्तेन अथवा विशिष्टेन व्याख्यानेन समाहिता वर्तते। योगम् इत्यत्र युज्यते ब्रह्मचारी योगम् इत्यत्र
मतान्तरमपि अस्ति। कथयति अत्र भाष्यप्रयोगादेव योगाद्वितीयेत्यन्ये, नाम योग इति शब्दात् भाष्यप्रयोगादेव, नाम भाष्ये एवं प्रयोगः कृतः, कः युज्यते ब्रह्मचारियोगम् अतः द्वितीया इति केचन अन्ये आचार्याः मन्वते। नागेशेन तु युक्तिः काचिद् भिन्ना प्रदर्शिता अस्ति, सा च अस्माभिः पठिता। तदर्थं नागेशयुक्तेः अवगमनाय किञ्चित् न्यायपरिचयः अस्ति चेत् अत्रत्यः विचारः पूर्णतया अवगन्तुं शक्यः। अस्तु, अग्रे कथयति भूषा कर्मेति वार्तिकं, पुनः अग्रे वार्तिकमस्ति अत्र। युजि सृजियुज्यो श्यंस्तु इति तु वार्तिकं सम्पन्नम्। अग्रे वार्तिकमस्ति भूषा कर्म किरादिनां चान्यत्रात्मने पदात् इति। कोऽर्थः? तत्र भूषा कर्म किरादिनाम् इति षष्ठ्यन्तम् एकं पदम्, च इति अव्ययपदम् आत्मने पदात्, अन्यत्र इति अव्ययपदम् आत्मने पदात् इति पञ्चम्यन्तं पदं। व्याख्याता कथयति भूषा कर्म किरादि सन् येषां द्वन्द्वः, एवं खलु, भूषा कर्म येषां, ते भूषा कर्माणः के धातवः, एवं खलु। मूले एव वार्तिकस्य अर्थः उक्तः वर्तते, परन्तु व्याख्याता ततः पूर्वं अर्थं प्रति नयनात् पूर्वं किं किं कथयन् अस्ति इति अपि सकृत् वयं पश्यामः। कथयति अन्यत्र इति प्रथमान्तात् स्वार्थे त्रल्, अन्यत्र इति नाम प्रथमान्तात् स्वार्थे तल् प्रत्ययः वर्तते इति कथयति। सप्तम्यास्त्रल् इति भवति वस्तुतः, प्रथमान्तात् स्वार्थे त्रल् इति चेत् अयं विधिः द्रष्टव्यः, तद्धितेषु अन्वेष्टव्यः, अथवा व्यत्ययेन कदाचित् स्यात्। अस्तु, अग्रे कथयति आत्मनेपदात् अन्त्यकर्मकार्यम् इति लभ्यते। भूषा कर्म किरादिनां च अन्यत्र आत्मनेपदात् इति किं लभ्यते? अन्ते इति न क्षन्तव्यः, आत्मनेपदात् अन्यत् कर्मकार्यम् इति लभ्यते। अग्रे कथयति भूषा कर्मक्रिया येषां वाच्यतया ते भूषा कर्माणो धातवः, भूषा भूषणक्रियावाचिनाम् इति यावत् तदाह भूषावाचिनाम् इत्यादिना मूले वार्तिकार्थः द्रष्टव्यः। भूषावाचिनाम् अर्थात् धातूनाम् इत्यर्थः, किरादिनां सन्नन्तानां च, किरादयः केचन धातवः वर्तन्ते, किरश्च पञ्चभ्यः इत्यादिषु अस्माभिः दृष्टाः। सन्नन्तानां च धातोः कर्मणः समानकृतिकादिच्छायां वा इत्यनेन यः सन् विधीयते तादृशसन्नन्तानाम्, अथवा अन्योपि सन् स्वीकर्तुं शक्यः। स्वार्थिकः एकः सन्, इच्छार्थश्च अपरः सन्, एवं सनो भेदाः पठिताः खलु। कथयति सन्नन्तानां च यक्चिणौ चिण्वदिट् च न इति वाच्यमित्यर्थः। एवं खलु, न दुः स्नुनुमां यक्चिणौ, तत्र उक्तं खलु येषां कर्मकर्तृ यक्चिणौ न स्तः, तत्सम्बद्धमिदं वार्तिकम् इति भाति। अतः एव अयमर्थः लब्धः खलु, कः भूषादिवाचिनां किरादिनां सन्नन्तानां च यक्चिणौ चिण्वदिट् च न वाच्यमित्यर्थः। अस्तु, वार्तिकार्थः ज्ञातः। इदानीम् उदाहरणं पश्यामः। उदाहरणमस्ति अलङ्कुरुते कन्या इति इत्यस्ति खलु। स्वयमेव अन्यप्रयत्नं विना भूषणक्रियावतीत्यर्थः, एवं खलु। कथयति अत्र भूषार्थकत्वात् कर्मकर्तरि तङेव न तु यक्,
प्रकृतवार्तिकेन यकः निषेधः कृतः तं तु भवति। एवं खलु। अलमकृता इति कथयति अत्र तङेव न तु चिण्। एवं खलु। लुङि लुङि अयं विशेषः उच्यमानः अस्ति। चिण् न भवति, चिणः निषेधः अत्र कृतः तावदेव। अलमकृता इति भवति। अलमिति उपपदे सति अडागमः भवति, कृत् कृ इति भवति, तप्रत्ययः च भवति इति भावः। अलमकृता इति अलङ्कुरुते इति लट् चेत् अलमकृता इति लुङ् इति भावः। व्याख्याता कथयति लुटि तु अलङ्कर्ता इत्येव, न तु चिण्वदिटौ, अन्यथा अलङ्कारिता इत्यपि स्यात् इति भावः। सम्यक्। इति भूषाकर्मणः धातोः उदाहरणं दत्तम्। अलम् इति गतिसंज्ञकयोजनकारणात् प्रकृते अलङ्कारार्थः गम्यते। स्वतन्त्रः कृ धातुस्तु अलङ्कारार्थकः न। सम्यक्। अग्रे कथयति अवकिरते इति, अवकिरते हस्ति इति कथयति। हस्तिनम् अवकिरति कुसुमादिः इत्यत्र मुख्यकर्तरि लकारः, तत्र हस्तीकर्म तस्य कर्तृत्वविवक्षायां, नाम कर्मकर्तृत्वविवक्षायाम् इति भावः। स्वयमेव पुष्पप्रयत्नं विना वृक्षादिसमीपं गच्छन् पुष्पादिभिः अवकीर्णवान् भवति इत्यर्थः। कः? हस्ती इति भावः। कथयति अत्रापि तङेव न तु यगादि। प्रकृतेपि तङेव भवति, यगादिस्तु न भवति, अन्यथा अवकीर्यते इति किमपि अनिष्टं रूपं भवति स्म। अवाकीर्ष्टा लुङि लुङि अस्ति। कथयति लिङ्सिजोरात्मनेपदेषु इति वेट्। सम्यक्। चिणादिकं तु न भवति इति भावः। अवाकीर्ष्टा इत्येव भवति, अवाकारी इति किमपि अनिष्टं रूपं भवति स्म इति भावः। एवं खलु। अग्रे कथयति गिरते इति। किरादिषु गृ अपि अस्ति खलु। कथयति ओदनं स्वयमेव इति शेषः, इदमपि योजनीयम् अत्र उदाहरणम् अवगन्तुं। गिरते ओदनं स्वयमेव। कथयति गृनिगरणे अयं किरादिः, अतः प्रकृते अपि यक् न भवति इति भावः, तं तु भवति इति भावः। सम्यक्। आद्रीयते। कथयति दृङ् आदरणे अयमपि किरादिः। कथयति शप्रत्यये रिङ् शयक् लिङ्षु इति लिङ् इति रिङ्। अतिथिम् आद्रीयते इति मुख्यकर्तरि। एवं खलु। इत्यस्ति। आद्रीयते अतिथिरिति कर्मकर्तरि स्वयमेव आदरणाश्रयः इत्यर्थः इति उदाहरणस्य अर्थः इति भावः। अत्र यद्यपि शे यकी चन विशेषः, शं कुर्मः यकं कुर्मः चेदपि विशेषो नास्ति। क्व आद्रीयते इत्यत्र यतः रिङ् इति भवति खलु, ततः इयङ् इति भवति। तथापि न्याय्यः श एव। कुतः? यकः निषिद्धत्वात्। यतः यक् तु निषिद्धः। स्वरे वा विशेषः, तं तु ङित्वादेव सिद्धः। एवं खलु। कस्य? दृङ् इत्यत्र सः ङित् अस्ति खलु। कथयति अतिथेः अभिहितत्वात् प्रथमेति विशेषः। वा न वा? आद्रीयते अतिथिः स्वयमेव इत्यत्र। सम्यक्। ततः आर्द्रता। आर्द्रता प्रायः लुङीद सत्यं। कथयति अग्रे व्याख्याता आदृतेति। चिणः अनेन निषेधे ह्रस्वादङ्गादिति स्योलोपः तावदेव। उच्यति कित्वम्, अतः गुणः न भवति। दृ दकारात् परतः ऋवर्णः तथैव श्रूयते इति भावः। एवं खलु। इति किरादिनामपि, नाम भूषाकर्मकिरादिसनाम् इत्यत्र किरादिनामपि उदाहृतम्। इदं व्याख्याता कथयति
अथ सन्नन्तस्य उदाहरति चिकीर्षते कट इति अस्ति खलु मूले। चिकीर्षते कटः कथयति स्वयमेव कर्तुम् इच्छाविषयः इत्यर्थः। तदेव अतिशयसौकर्य विवक्षया एव सर्वमिदं भवति। कथयति नन्निच्छायाः, तत्र नन्विच्छ वकारः लुप्तः वर्तते मम टीकायां, भवताम् अपि यदि अस्ति तर्हि सम्यक् कुर्वन्तु, अन्यथा तु सम्यक् एव अस्ति। नन्विच्छायाः ननु इच्छायाः पुरुषरूपकर्तृनिष्ठत्वात् कटरूपकर्मनिष्ठत्वाभावात् इच्छायां सत्याम् असत्यां च कटे कर्मणि वैलक्षण्यादर्शनाच्च कर्मस्थक्रियत्वाभावादिह कर्मवत्वस्य अप्रसक्तेः तन्निषेधः व्यर्थः इत्यतः इच्छाया इति मूले पश्यन्तु। इच्छायाः कर्तृस्थत्वे अपि करोति क्रियापेक्षमिह कर्मस्थक्रियत्वं, करोति क्रियापेक्षम् अत्र कर्मस्थक्रियत्वं ज्ञातव्यमेव इति भावः। एवं खलु अतः कर्मस्थक्रियात्वाभावात् प्रकृते कर्मवद्भावो न भवति इति न शङ्कनीयम्। अतः अयं निषेधोऽपि युज्यते एव इति भावः। एवं खलु इति एतत् वार्तिकगतः कश्चन विशेषः अस्माभिः पठितः। अधुना अग्रे रुधधातोः विशेषः कश्चन अवलोक्यते। निषेधः अस्ति। सूत्रं वर्तते न रुधः इति। न रुधः इत्यत्र सूत्रे तत्र न इति अव्ययं भवति, रुधः इति तु पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। च्लेः सिच् व्याख्याता किमपि कथयति, च्लेः सिच् इत्यतः च्लेरिति चिण्ते पदः इत्यतः चिणिति चानुवर्तते। तदाह अस्मात् च्लेश्चिण्णेति मूले पश्यन्तु, अस्मात् च्लेः चिण् न भवति इति भावः। सम्यक् कथयति अवारुद्धगौः स्वयमेव इति शेषः। स्वयमेव अवरोधनक्रियाविशेषस्य अवरोधनक्रियायाः विषयो भवति इति भावः। अग्रे कथयति कर्मकर्तरीत्येव, एवमेव अत्र नाम केवलं रुध इत्येतस्मात् चिरेः चिण् न स्यात् इति वक्तुं केवलम् इदं सूत्रमत्र नोपात्तं वर्तते। कर्मकर्तुः सम्बन्धः वर्तते अत्र। अवारुद्धगौः इत्यत्र गौः इति कर्मकर्तृभूत एव खलु, अवारुद्ध इति तु लुङि अस्ति। सम्यक्। अतः च्लेः प्रकृते चिण् न भवति। सम्यक्। च्लेः सिच् तु भवति, परन्तु झलोझलि इत्यनेन तस्य लोपः भवति, तावदेव। अनन्तरं झषस्तोर्धोधः इत्यादि सर्वं प्रक्रियां निरूह्य अवारुद्धः इति रूपमत्र सिद्धं भवति। व्याख्याता कथयति अचः कर्मकर्तरि इत्यतस्तदनुवृत्तेरिति भावः। अवारोधि गोर्गौपेन इति मूले पश्यन्तु। कर्मकर्तरि इत्येव अवारोधि गौः गोपेन, इह गोः कर्मणः कर्तृत्वविवक्षायाः अभावात् न चिणनिषेधः इति भावः। अत्र चिणो निषेधो न भवति इति भावः। सम्यक्। इति एतावान् विशेषः नरुधः इति सूत्रगतः भवति। सम्यक्। अग्रिमं सूत्रमादाय अग्रिमे पाठे उपस्थिताः भविष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति जनैर्गुण्यैर्महर्षिभिर्हरति वन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तराम्
पूर्वार्धे कथिता स्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च कर्मकर्तृतिङ्प्रकरणस्यास्य अस्माकं क्रमे एष तृतीयः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।